मोहतमो मम नष्टम् त्वद्वचना न कष्टम् शिष्टमिदं मयि हृत्परमात्मनि तुष्टम् ज्ञानरविहृदि भातः स्वावरणाख्यतमोतः वापिगतं गतं भवदीक्षा सौखलुकाममदीक्षा काममदीक्षा क्लेशरुजामरणेन त्वच्चरणस्मरणेन अस्मि कृतार्थ इहेश श्रीश परेश महेश ुघं तव पादम् को न भजेदविवादम् दैववशाद्धृदिमेयं दर्शितवानसि मेयम् चित्रमिदं सदमेयः सोप्यभवद्धृदि देवसुरर्षिसुगेयः सोऽद्यकथं महेयः आश्रिततापहरन्तम् पातकदैन्यहरन्तम् नौमि शिवं भगवन्तम् यत् जगद्भ्रम एषः कल्पित एव स शेषः भ्रान्ति द्वय एव वेदिमयाद्य स एव शान्तिपदं तव पादम् नौमि सुसेव्यमखेदम् स्वार्थदमाद्यमनन्तम् हापितकामधनन्तम् देवो भावो राधसिद्ध सत्यो नित्यो बुद्ध शुद्ध पूर्वो हर्ता कर्ता भिन्नस्त्वम् न पाता माता भिन्नस्त्वम् नः पाता माता भिन्नस्त्वं न पाता माता